अस्य श्री श्री कृष्णगोपालसहस्रनामस्तोत्र महामन्त्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं मायाशक्तिः चन्द्रः कीलकम्। श्रीकृष्णचन्द्रभक्तिफलप्राप्तये श्रीकृष्णगोपालसहस्रनामस्तोत्रजपे विनियोगः। प्रकारान्तरम्। ॐ ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्रीवृन्दावननिवासः कीलकम्। श्रीराधाप्रियं परं ब्रह्मेति मन्त्रः। धर्मादिचतुर्विध पुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ॐ नारद ऋषये नमः। श्री गोपालकृष्ण देवतायै नमः। ध्यानम्। कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलया कण्ठे च मुक्तावलिम्। गोपस्त्री परिवेष्टितो विजयते गोपाल चूडामणिः। ॐ श्री गोपालो महीपालो वेदवेदाङ्गपारगः कृष्णः कमलपत्राक्षः पुण्डरीकः सनातनः। ॐ श्री गोपालो महीपालो वेदवेदाङ्गसारगः कृष्णः कमलपत्राक्षः पुण्डरीक सनातनः। गोपतिर्भूपतिस्यास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान्। जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहूभर्ता हर्ता वाराहमूर्तिमान्। नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेशो महाचन्द्रः शर्वरीप्रियकारकः। कमलामुखलोलाक्षः पुण्डरीकसुभावः दुर्वासाः कपिलो भौमसिन्धुस्सागरसङ्गमः। गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रः। गोवर्धनवरप्रदः। नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामवरप्रदः। आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः। कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारकृपाकारः कोकिलस्वरभूषणः। रामो नीलाम्बरो देवो हली द्विवदमर्दनः सहस्राक्षपुरी भेत्ता महामारी विनाशनः। शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः। नरो नारायणो धीरो धरावतिरुदारधी श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। बृन्दापतिः कुलं ग्रामी धाम ब्रह्म सनातनः रेवतीरमणो रामः प्रियश्चञ्चललोचनः। रामायणशरीरश्च रामो रामः श्रियः पतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः। राधा राधयिता राधी राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधामोहनतत्परः। राधावशीकरो राधाहृदयाम्बोजषट्पदः राधालिङ्गनसम्मोदो राधानर्तनकौतुकः। राधा सङ्गातसम्प्रीति राधा कामफलप्रदः बृन्दापतिः कोकनिधिः कोकशोकविनाशनः। चन्द्रापतिः चन्द्रपतिः चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः। रामो दाशरथी रामो भृगुवंशसमुद्भवः। आत्मा रामो जितक्रोधो मोहो मोकान्तभञ्जनः वृषभानुभवो भावी काश्यपिः करुणानिधिः। कोलाहलो हलो हाली हली हलधरप्रियः राधामुखाब्जमार्ताण्डो भास्करो रविजो विधुः। विधिर्विधाता वरुणो वारुणो वारुणीप्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बलिः। नीलाम्बरो रौहिणेयो जरासन्धवधोमलः। नागोजवाम्भो विरुदो वीरः वरदो बली। गोपदो विजयी विद्वान् शिपिविष्टः सनातनः। परशुरामवचोग्राही वरग्राही शृगालः। धमघोषोपदेष्टा च रथग्राही सुदर्शनः। वीरपत्नी यशस्त्राता जराव्याधि विघातकः। द्वारकावासतत्त्वज्ञो हुतासनवरप्रदः। यमुनावेगसंहारी नीलाम्बरधरः प्रभुः। विभुः सरासरो धन्वी गणेशो गणनायकः। लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशकः। वामनो वामनीभूतो वमनो वमनारुहः। यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः। उलूखली महामानो दामबद्धाह्वयीशमी। भक्तानुकारी भगवान् केशवः अचलधारकः। केशिः मधुहा मोही वृषासुरविघातकः। अघासुरविघाती च पूतना मोक्षदायकः। कुब्जा विनोदी भगवान् कंसमृत्युर्महामुखी। अश्वमेधो वाजपेयो गोमेधो नरमेधवान्। कन्दर्पकोटिलावण्यः चन्द्रकोटिसुशीतलः। रविकोटिप्रतीकासो वायुकोटि महाबलः। ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः। कमली कमलाक्षश्च कमलामुखलोलुपः। कमलाव्रतधारी च कमलाभः पुरन्दरः। सौभाग्याधिकचित्तश्च महामायी मदोत्कटः। ताटकारी सुरत्राता मारीचक्षोभकारकः। विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः। लङ्काधिपकुलध्वंसी विभीषणवरप्रदः। सीतानन्दकरो रामो वीरो वारिधिबन्धनः। खरदूषणसंहारी साकेतपुरवासवान्। चन्द्रावलिपतिः कूलः केशिकंसवधोवरः। माधवो मधुहा माध्वी माध्विको माधवी विभुः। मुञ्जाटवी गाहमानो धेनुकारिर्दशात्मजः। वंशीवटविहारी च गोवर्धनवनाश्रयः। तथा तालवनोद्देशी भाण्डीरवनशङ्करः। तृणावर्तकृपाकारी वृषभानुसुतापतिः। राधाप्राणसमो राधावदनाब्जमधूकटः। गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः। क्रीडा कमलसन्दोः गोपिका प्रीतिरञ्जनः। रञ्जको रञ्जनो रङ्गो रञ्जीरञ्जमहीरुहः। कामः कामारिभक्तश्च पुराणपुरुषः कविः। नारदो देवलो भीमो बालो बालामुखाम्बुजः। अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः। वृषभः पर्वतो ग्रामो नदी पवनवल्लभः। पद्मनाभः सुरज्येष्ठो ब्रह्मरुद्रो हि भूषितः। गणानां त्राणकर्ता च गणेशो ग्रहिणो ग्रही। गणाश्रयो गणाध्यक्षो क्रोडीकृतजगत्त्रयः। यादवेन्द्रो द्वारकेन्द्रो मधुरावल्लभोधुरी। भ्रमरः कुन्तली कुन्ती सुतरक्षी महामनाः। यमुना वरदाता च काश्यपस्य वरप्रदः। शङ्खचूडवदोद्धामो गोपीरक्षणतत्परः। पाञ्चजन्यकरो रामी त्रिरामी वनजोजयः। फाल्गुनः फल्गुनसखो विराधवदकारकः। रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः। कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः। अङ्कुशो भूसुरो भावो भामको भ्रामको हरिः। सरलः शाश्वतो वीरो यदुवंशशिवात्मकः। प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः। महाधनो महावीरो वनमाला विभूषणः। तुलसीदामसो भार्यो जालन्धरविनाशनः। सूरः सूर्यो मृकुण्डुश्च भास्वरो विश्वपूजितः। रविस्तमोह वह्निश्च बाडबो बडबानलः। दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः। गोपीनाथो महीनाथो बृन्दानाथो वरोधकः। प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोमतिः। गङ्गा च यमुनारूपो गोदा वेत्रवती तथा। कावेरी नर्मदा तापी। गण्डकी सरयूरजः। राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः। सुधामयो अमृतमयो योगिनां वल्लभः शिवः। बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्विष्णुः शचीपतिः। वंशी वंशधरो लोको विलोको मोहनाशनः। रवरावो रवो रामो बलो बालो बलाहकः। शिवो रुद्रो नलो नीलो लाञ्छली लाञ्छलाश्रयः। पारदः पावनो हंसो हंसारूढो जगत्पतिः। मोहनी मोहनो मायी महामायो महासुखी। वृषो वृषाकपिः कालः कालीदमनकारकः। कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः। कोमलो वारुणी राजा जलजो जलधारकः। हारकः सर्वपापघ्नः परमेष्ठी पितामहः। खड्गधारी कृपाकारी राधारमणसुन्दरः। द्वादशारण्यसम्भोगी शेषनागफणालयः। कामश्यामः सुखश्रीदः श्रीपतिः श्रीनिधिः कृतिः। हरिर्हरो नरो नारो नरोत्तमयिषुप्रियः। गोपालचित्तहर्ता च कर्ता संसारतारकः। आदिदेवो महादेवो गौरी गुरुरनाश्रयः। साधुर्मधुर्विधुर्धाता त्राता क्रूरपरायणः। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः। वनं वदी वनाध्यक्षो महावल्यो महामुनिः। स्यमन्तकवणी प्राज्ञः विघ्नो विघ्नविघातकः। गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः। वर्धन्यो वर्धनो वर्धी वर्धिष्णुस्तु सुखप्रियः। वर्धितो वर्धको वृद्धो बृन्दारकजनप्रियः। गोपालरमणी भर्ता साम्बकुष्ठविनाशनः। रुक्मिणीकरणप्रेमा प्रेमी चन्द्रावलीपतिः। श्रीकर्ता विश्वभर्ता च नारायण नरो बली। गणो गणपतिश्चैव दत्तात्रेयो महामुनिः। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः। स्वश्रेयसं शिवं भद्रं भावुकं भवुकं शुभं। शुभात्मकः शुभस्यास्त प्रशस्तो। मेघनादः। ब्रह्मण्यदेवो दीनानाम् उद्धारकरणक्षमः कृष्णः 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 कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मीली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृती म्लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुः हरिः सत्यो जनार्दनः हंसो नारायणो नीलो लीनो भक्तिपरायणः जानकीवल्लभो रामो विरामो विषनाशनः सिंहभानुर्महाभानुः वीरभानुर्महोदधिः समुद्रोऽब्धिरकूपारः पारावारस्तरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलास्वतरो रामो रामायणप्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भागी भयावहः पार्वती भाग्यसहितो भर्ता लक्ष्मी सहायवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः सुरारिन् लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमारीर्यमनो यमी यमविघातकः वंसुली पांसुली पांसुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माला माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभुः मणिर्दिनमणिश्चैव केदारो बदरीश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः अमरारिनिहन्ता च सुधासिन्धुविधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः श्रीकर्ता। श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः। श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः। वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः। चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेशो गोपालः सर्वपालकः। अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः। पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः। विष्णुर्दामोदरः कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः। शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः। निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञ कमलारूपतत्परः। हृषीकेशः पीतवासा वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनो विभुः। पुराणः पुरुषश्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्रधरः सान्यपाणिश्चतुर्भुजः। गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः बृन्दावनचरः सौरिः वेणुवाद्यविशारदः। तृणावर्तान्तको भीमसाहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः। धेनुकासुरसंहारी पूतनारिः नृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः। अप्रमेयः प्रभुः प्राज्ञः प्रतर्क्यस्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरस्यान्तो जगद्गुरुः। अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः। धात्रीपति अमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः। कोटिमन्मदसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततनुर्गोपगोपिका परिवेष्टितः। पुल्लारविन्दनयनः चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हिबर्हावतंसकः। मुरलीनिनद आह्लादो दिव्यमालाम्बरावृतः सुकपोलयुगः शुभ्रो युगलः सुललाटकः। कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुः चतुर्मूर्तिस्त्रिविक्रमः। कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः। मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः। विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः। समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथ वैभवः। गोपनारीप्रियो दान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम्। सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः। आदितेयप्रियो दैत्यभीकरो यदुशेखरः जरासन्दकुलध्वंसी कंसारातिः सुविक्रमः। पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः। रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः। मित्रविन्द नाग्नजिति लक्ष्मणा समुपासितः सुधाकरकुले जातो ननन्तः प्रबलविक्रमः। सर्वसौभाग्यसम्पन्नो द्वारकापट्टणस्थितः भद्रा सूर्यसुतानाथो लीलामानुष विग्रहः। सहस्र षोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः। गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः। सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो दुरन्धरः। महानुभावः कैवल्यदायको लोकनायकः। आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः। असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणम् सर्वकारणम्। गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः। विश्वक्सेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः। सत्यव्रतः सत्यरतः सत्यधर्मपरायणः। आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः। कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः। भक्तवस्यो गुणातीतः सर्वैश्वर्यप्रदायकः। दमघोषसुतद्वेषी बाणबाहुविखण्डनः। भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः। कौन्तेयप्रियबन्धुश्च पार्थरथः सारथिः। नारसिंहो महावीरः स्तम्भजातो महाबलः। प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः। उपेन्द्र इन्द्र वरजो वामनो बलिबन्धनः। गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः। शेषपर्यङ्कशयनो वैनतेयरथो जयी। अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः। योगीश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः। योगिहृत्पङ्कजावासो योगमायासमन्वितः। नादबिन्दुकलातीतः चतुर्वर्गफलप्रदः। सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः। देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः। सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः। तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः। ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः। श्रीनिवासः सदानन्दो विश्वमूर्तिः महाप्रभुः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। समस्तभुवनाधारः समस्तप्राणरक्षकः। समस्तः सर्वभावज्ञो गोपिका प्राणवल्लभः। नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलम्। व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः। पूर्णानन्दघनीभूतो गोपवेषधरो हरिः। कलापकुसुमश्यामः कोमलस्यान्तविग्रहः गोपाङ्गनावृतो अनन्तो बृन्दावनसमाश्रयः। वेणुनादरतश्रेष्ठो देवानां हितकारकः जलक्रीडा समासक्तो नवनीतस्य तस्करः। गोपालकामिनी जारः चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः। अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रः शेखरो देवशेखरः। विज्ञानज्ञानसन्धानः तेजोराशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दार विग्रहः। भक्तदारिद्र्यशमनो भक्तानां प्रीतिदायकः भक्तादीनमनाः पूज्यो भक्तलोक शिवङ्करः। भक्ताभीष्टप्रदः सर्वभक्तागौघनिकृन्तकः अपारकरुणासिन्धुः भगवान् भक्ततत्परः। इति श्री गोपालकृष्णनाम्नां सहस्रमीरितम्। इति श्री राधिकानाथ नाम्नां सहस्रमीरितम्। स्मरणात् पापराशीनां खण्डनं मृत्युनाशनम्। वैष्णवानां प्रियकरं महादारिद्र्यनाशनं ब्रह्महत्या सुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसम्भवं सहस्रनाम पठनाः सर्वे नश्यन्ति तत्क्षणात्। महादारिद्र्ययुक्तो वै वैष्णवो विष्णुभक्तिमान्। कार्तिक्यां यः पठेद्रातौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमा सुगन्धी पुष्पचन्दनैः। पुस्तकं पूजयित्वा च नैवेद्यादिभिरेव च राधाधान्याङ्कितो धीरो वनमाला विभूषितः। शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं चैत्रे कृष्णे च शुक्ले च कुहू सङ्क्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहये क्षणात्। तुलसीमालया युक्तो वैष्णवो भक्तितत्परः। रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः। पठेन्नाम सहस्रं च तत सिद्धिः प्रजायते। महानिशायां सततं वैष्णवो यः पठेत् सदा। देशान्तरगत लक्ष्मीः समायाति न संशयः। त्रैलोक्ये तु महादेवी सुन्दर्यः काममोहिताः। मुग्धा स्वयं समायान्ति वैष्णवं च भजन्ति ताः। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। गर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिम्। राजानो वसतां यान्ति किं पुनः क्षुद्रमानुषाः। सहस्रनामश्रवणात् पठनात् पूजनात् प्रिये धारणा सर्वमाप्नोति वैष्णवो नात्र संशयः। वंशीवटे च व्यवटे तथापि पलके धवा कदम्बपादपतले श्री गोपालस्य सन्निधौ। यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरं। कृष्णेनोक्तं राधिकायै तया प्रोक्तं पुरा शिवे। नारदाय मया प्रोक्तं नारदेन प्रकाशितः। मया तव वरारोहे प्रोक्तमेतत् सुदुर्लभम्। गोपनीयं प्रयत्नेन न प्रकाश्यं कदाचन। शठाय पापिने चैव लम्पटाय विशेषतः। न दातव्यं न दातव्यं न दातव्यं कदाचन। देयं शान्ताय शिष्याय विष्णुभक्तिरताय च। गोदानब्रह्मयज्ञादेर्वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेद्ध्रुवम्। मोहनं स्तम्भनं चैव मारणोच्चाटनादिकं यद्यद्वाञ्छति चित्तेन तत्तत्प्राप्नोति वैष्णवः। एकादश्या नरस्नात्वा सुगन्धद्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणम्। ततः प्रारम्भकर्तासौ सर्वं प्राप्नोति मानवः। शतावृत्तसहस्रं च यः पठेत् वैष्णवो जनः। श्री बृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति। न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित्। सर्पादिभूतयक्षाद्या नश्यन्ते नात्र संशयः। श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा। यद्गृहे च सहस्रं च नाम्नां तिष्ठति पूजितम्। श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा। यद्गृहे च सहस्रं च नाम्नां तिष्ठति पूजितम्। इति श्रीसम्मोहनतन्त्रे हरगौरी संवादे श्री गोपालकृष्ण सहस्रनामस्तोत्रं समाप्तम्।